अथ अग्निप्रदक्षिणम् अग्ने नय राये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुराण मे नो भूयिष्ठान्ते न मुक्तिं विधेम प्रवशुक्राय भानवे भानुवे भरध्वगुं हव्यं मतिं चाग्नजेषु पूतम् यो दैव्यानि मानुषा जनूगुष्यन्तर्विश्वानि विद्मना जिगाति अच्छागिरो मतयो देवयन्तीरग्नीयन्ति द्रविणं भिक्षमाणः सुसन्दृशगुं सुप्रतिकग्गुस्वञ्च गुं हव्यवाहमरतिं मानुषाणा अग्ने त्वमस्मद्युयोध्यमि वा अनग्नित्रा पुनरस्मभ्यगुं सुविताय देवक्षां विश्वेभिरजरेभिर्यजत्र अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति विश्वा पृथ्वी बहुलान उर्वी भवायतनयायशो प्रकार वो मनना वच्यमे इम न थे वयंत दक्षिणावाडवाजिनी प्राच्येति हविर्भरए घृताची सकते अग्ने नम डे नम त्रिस्ते नमः चतुस्ते नमः पञ्चकृत्वस्ते नमः दशकृत्वस्ते नमः शतकृत्वस्ते नमः आसहस्रकृत्वस्ते नमः अपरिमितकृत्वस्ते नमः नमस्ते अस्तु मामाहिगुंसीः नमस्ते दारुहपत्याय नमस्ते दक्षिणाग्नये नम आहवनीयाय महावेद्यै नमो नमः काण्डद्वयोपपाद्याय कर्मब्रह्मस्वरूपिणे स्वर्गापवर्गरूपाय यज्ञेशाय नमो नमः यज्ञेशाच्युतगोविन्दमाधवा अनन्तकेशव कृष्णविष्णो हृषिकेशवासुदेव नमोऽस्तु ते अहं परस्तादहमवस्तादहं दाहा ज्योतिषापितमो बवार यदन्तरिक्षं तदु मे पिता भूदहगुं सूर्यमुभयतो ददर्शाहं भूयासमुत्तमः समानानाम् मत्कर्म कुर्वतां पुंसां कर्मलोपो भवेद्यदि तत्कर्मसफलं सफलं युस्तिस्रः कोट्यो महर्षयः अपराधसहस्राणि क्रियन्तेऽहर्निषं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वर प्रायश्चित्तान्यशेषाणि तानि कर्मात्मकानि वै यानि तेषामशेषाणां कृष्णानुस्मरणं परम् प्रमादात् कुर्वतां कर्म प्रत्यवेताध्वरे यदि स्मरणादेव तद्विष्णोः सम्पूर्णं स्यादिति स्मृतिः विष्णुर्विष्णुर्विष्णुर्विष्णुः विष्णुर। यत्करोमि यदस्न्यामि यज्जुहोमि ददामि यत् यत्तपस्यामि वार्ष्णेय तत्करोमि त्वदर्पणम् बृहत्सामेति मन्त्रेण तिलकं धारयेत् बृहत्सामक्षत्रबद्वृद्धवृष्णियं दृष्टुभौज शुभित मुग्रवीर किस्ोमे न पंचदशे न मध्यमद वाते न सगरेण रक्षा हे वो